सीता उवाच उपतस्ते महायोगं सर्वदोषविनाशनं कृताञ्जलि रामपत्नी साक्षात् पतिमिवाच्युतं नमस्यामि महायोगं कृतान्तं गहनं परं दाहकं सर्वभूतानां ईशानं कालरूपिणं नमस्ये पावकं देवं शाश्वतं मुखं योगिनं कृत्यवसनं भूतेशं परमं पदम् आत्मानं दीप्तवपुषं सर्वभूतहृदि स्थितं तं प्रपद्ये जगन्मूर्तिम् प्रभवं सर्वतेजसा महायोगेश्वर वह्नि मादित्यं परमेष्ठिनं प्रपद्ये शरणं रुद्रं महाग्रासं त्रिशूलिनं कालाग्नियोगिनामीशं भोगमोक्षफलप्रदं प्रपद्ये त्वां भूर्भुवस्वास्वरूपिणं हिरण्यमये गृहे गुप्तं महान्तन्ममितौ जसां वैश्वानरं प्रपद्येऽहं सर्वभूतेष्वस्थितं हव्यकव्यवहं देवं प्रपद्ये प्रपद्ये तत्परं तत्त्वं वरेण्यं सवितः शिवम् भार्गं वाग्नि परं ज्योति रक्ष मां हव्यवाहन इति वह्नाष्टकं जत्वा रामपत्नी यशस्विनी ध्यायन्ति मनसा तस्तु राममौनि मिलिते क्षणा इति कूर्मपुराणे पूर्वभागे चतुरस्रादशान्तर्गतं सीताया कृतम् अग्निस्तोत्रं सम्पूर्णम्